एते भूमिभारकाः एतेषामरोधेन ब्रह्मकर्म समारभे देवस्य धीमहि धियो यो नः श्री काशी विश्वेश्वराज्ञया प्रवर्तमानस्य ब्रह्मणः द्वितीयपरार्धे श्वेतपरार्धे वैवस्वतमन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे विद्यस्य उत्तरदिग्भागे आर्यावर्तैकदेशे अभिमुक्त वाराणसी क्षेत्रे हसीवर्णयोर्मध्ये आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्ठे विराजते उत्तरवाहिन्याः भागीरथ्याः पश्चिमे तीरे ब्रह्मणाळे महामणिकर्णिका क्षेत्रे श्री विश्वेश्वरादित्रयस्त्रिंशत्कोटिपरिवारदेवता गोब्राह्मण हरिहर सन्निधौ अस्मिन् वर्तमान व्यवहारिक बारहस्पतिमानेन सौरचान्द्रमानाभ्यां चांद्रमानाभ्यां श्री विश्वावसुनाम संवत्सरे कृष्णपक्षे त्रयोदश्या उपरि चतुर्दश्यां तिथौ भानुवासरयुक्तायां उत्तराषाढा नक्षत्र उपरि तत्काले श्रवण नक्षत्रयुक्तायां शुभयोगे शुभकरण एवं विशेषनिष्ठायां शुभतिथौ महाशिवरात्रि महापर्वणि समिति महापर्वणि पुण्यकाल समय प्रातः काल संकल्पित अनुसारेण त्रयात्मिक दीक्षान्तरेण प्रथम याम समये महामृत्युंजय देवालय सन्निधान समीपे महामृत्युंजय देवालय प्रांगणे अन्योन्य ब्राह्मण सहायेन यथाशक्ति रुद्रपारायण महंकरिष्ये प्रणो देवी सरस्वती बाजेभिर्वाजनीपति धीनाम वित्रियवतो महासरस्वत्यै नमः। ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सर्वलोकानां विजये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां दक्षिणैवमुपास्महे। ओम अस्य श्री रुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः संकर्षणमूर्ति स्वरूपो यो सावादित्य परमपुरुष शेष रुद्रो देवता। भगवते रुद्राय ओम नमस्ते रुद्रमन्यप उतो दैशवे नमः। नमस्ते अष्टधन्वने बाहुभ्यामुदते नमः। या दैशस्यवतमा शिवं बभूवते धनुः शिवा शरभ्या यातवतया नो रुद्रमृडया याते रुद्रशिवातनोरघोरा पापकाशिनी अयानस्तन भाषन्तमया गिरिशन्ताभिचाकशीः यामिशङ्गिरिशन्तहस्ते विभर्ष्यस्तवे शिवाङ्गिरधृताङ्कुरमाहिगं सेवपुरुषं जगत् शिवे नवचसात्वा गिरिशाध्यावदामसि यथानः सर्वमिज्जगत यक्ष्मकं सुमनः असत् अध्यभूतदधि भक्ता प्रथमो दैव्योऽभिषेको हेकश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौयश्चाम्रो अरुणौतवक्रस्तु मङ्गलः जयमागं रुद्राभितो दिक्षुश्रिता सहस्रशो वैशाखं हेड एमहे असौयोपसर्पजनीलग्रीवो विलोहितः उतैनं गोपा अतृषन्नतृषन्नतहार्यः उतैनं विश्वाभूतानि सतुष्टो प्रणयाजिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रपञ्चधन्वनस्त्वभयोराज्ञयोज्यां भगवो बपा सहस्राक्षसदेशे निषेर्यकल्याणां मुखाशिवो नः सुमना भव विद्यन्तनः कवर्तिनो विशल्यो बाणभागं मुदा अनेशन्नस्यैषभाभरस्य निषङ्गतिः याते हेतन्मे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वधस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामितते नमो बाहुभ्यां तवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अधो यैषधिस्तवारे अस्मन्निधेहिदम् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय
मृत्युंजयाय ईश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः फलोनां पतये नमो स्पिञ्जराय द्विजैमते पथीनां पतये नमो नमो पप्रशाय विव्याजिनेन्नानां पतये नमो नमो रायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यैकतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो मारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते वक्तीनां पतये नमो कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण विशतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाभिभ्योजिघागुंसुभ्योमिष्टदां पतये नमो नमो सिमद्भ्यो नक्तञ्जलभ्यो प्रदन्तानां पतये नमो नमः गिरिचराय कुलञ्चानां पतये नमो नमः ईशमद्भ्यो तन्भाभिभ्यश्च वो नमो नमः तन्भानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः सद्भ्यो विसृजद्भ्यश्च वो नमो नमः सद्भ्यो विद्यद्भ्यश्च वो नमो नमः वो नमो नमः स्वभ्यो जाग्रद्भ्यश्च वो नमो नमः स्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो सभाभ्यः सभापतिभ्यश्च वो नमो नमो देभ्यो स्वपतिभ्यश्च वो नमः विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्त्रिंहतेभ्यश्च वो नमो नमः गुत्सेभ्यो गुत्सपतिभ्यश्च वो नमो नमो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो दक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यश्चेभ्यश्च वो नमो नमः ईशकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वरेभ्यश्च वो नमो स्वभ्यश्वरेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्तिने च व्यप्तकेशाय च नमः सहस्राख्याय च नमो गिरिशाय च पिविष्टाय च नमो मेरुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिशीयसे च नमो वृद्धाय च संवृद्धने च नमो च प्रथमाय च नमः आशवे च आजराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्त्याय च ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो च कन्याय च बुद्धियाय च नमः ध्याय च प्रतिधर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय न्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो ब्रह्मिणे च वरोधिने च नमो बिन्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे विमले च नमस्तेक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुखन्वने च नमः श्रुत्याय च पद्याय च नमः प्राप्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो मात्याय च रेष्म्याय च नमो वास्तव्याय च वाद्भवाय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमः हन्त्रे च हनीयसे च नमो वृक्षेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शपधराय च गौर्याय च नमः भार्याय च भार्याय च नमः प्रधरणाय चोत्तरणाय च नमः आचार्याय च लाज्याय च नमः शिष्याय च भेन्याय च नमः च प्रवाह्याय च नमः हिरण्याय च प्रबद्धाय च नमः किंशलाय च क्षयनाय च नमः कवर्दिने च पुरस्तये च नमः गोच्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च कपरेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः शिष्याय च हरित्याय च नमः व्याय च लभ्याय च नमः भूर्याय च सूर्याय च नमः पन्याय च वर्णचर्याय च नमः पधुरमा चाभिघ्नते च नमः आख्यदते च प्रख्यदते च नमः भक्तिरिगेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमः आनिर्हतेभ्यो नमः
नमामि वर्गेभ्यः द्रावे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा लोमो येषां किञ्चनाममतो याते रुद्रशिवातनोर्घोरापापतो शिवारुद्रस्य भेषजेतया नामृतदेवसे इमागं रुद्राय तपसेकमर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा शिवसन्निपदे चतुष्पदे विश्वं प्रत्यङ्ग्रावे अस्मिन्ननातरं प्राणरुद्रोतनवमयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमनरायते पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमतमानो अर्भगं मान उक्षन्तमतमान उक्षितं मानो वधेः पितरं मोतमातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुष्मानो गोषुमानो अश्वेश्वरीरिषः मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ये गोघ्नमुदपोर्घ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नोऽधिदेव प्रोक्यथा च नः शर्म यच्छद्विपरः राजरिद्रेरुद्रस्तमानमन्यन्ते अस्मन्यवन्तसेनाः परिणो रुद्रस्य हेतुर्वृणज्ञपरिद्वेषस्य दुर्मजरघायो अवस्थिरामघवध्यन्तनश्वमेकायतनयाय मृळया वीडुष्टमशवतमशोदस्वनाभा परमे वृक्षायुधं निधाय निर्मसानाचरणागं निर्भलागहि विकृतविलोहि नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्तं दिवबन्धुताः सहस्राणि सहस्रावस्तव हृदयः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रो ये रुद्रादिभूम्या तेषागं सहस्रयोजने वदन्वानि जन्मसि अस्मिन् हत्यन्नरेऽन्तरिक्षे भवाधि नीलग्रीवासितिकण्ठाः शर्वादः क्षमाचराः नीलग्रीवासितिकण्ठा दिवगं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासर्गवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदाम्पति रक्षय ऐलप्रदायभ्यदः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदश्चिरे येषागुं सहस्रयोजने वधन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वातो वर्षविषवस्तेभ्यो प्राचेतश दक्षिणा दश प्रदे चेतशोते चेतशोर्ध्वास्तेभ्यो नमस्ते नामृडयन्तु देयं विस्मायश्च नाम भोजं भेदयामि त्र्यम्बकं यजामहे स्कन्धं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मज्जोर्मुक्षे यवामृतात् यो रुद्राग्नौ यो अप्सयवोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतं पाशा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो माभिशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवोम् अग्ना विष्णौ सजोषसे मा वर्धन्तु वाङ्गिरः यम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे ज्योतिश्च मे ज्ञानश्च मे शुश्च मे चित्तं च महाधीतं च मे वाच्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च मे आयुश्च मे आत्मा च मे धनुश्च मे जन्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगंश च मे शरीराणि च मे ज्येष्ठं च महाधिपत्यं च मे हर हर महादेव हर